ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 54 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र वयं तदेव पद्दन्नो मास हृन्नृसन् दोषन् एकं च कन्नुदन्नासञ्छस्प्रभृतिषु इति सूत्रसम्बद्धं विचारं कृतवन्तः। तत्रापि विशेषेण यूषन् शब्दमादाय अस्माभिः विमर्शः कृतः। तत्र तृतीयाद्विवचनादौ विभक्तौ परतः नकारस्य लोपः भवति। नाम तृतीयाद्विवचने बहुवचने, चतुर्थीद्विवचने बहुवचने, पञ्चमीद्विवचने बहुवचने, षष्ठी एकवचने नैव, षष्ठ्यां न भवति, सप्तम्यामपि न भवति, सप्तमी बहुवचने भवति। एतेषु सर्वेषु नकारस्य लोपः न लोपः प्रातिपदिकान्तस्य इत्यनेन भवति। तस्य असिद्धत्वात् अतोभिस ऐस् बहुवचने झल्येत् इत्यादीनि च कार्याणि तत्र न भवन्ति इति अस्माभिः तत्र पठितम्। ततश्च तत्र सप्तमी विभक्तेः एकवचने कश्चन विशेषः पठितः, विभाषा ङेष्योः इति सूत्रम्। अङ्गावयवः असर्वनामस्थाने यजाध्वादिपरः यः तस्याकारस्य लोपः वा स्यात् ङेष्योः परयोः इति तस्य सूत्रार्थः अस्माभिः दृष्टः। यूषणि यूषणि इति उदाहरणद्वयं तत्र अस्माभिः साधितम्। ततश्च पक्षे रामवत् रूपाणि भवन्ति। नाम यूषन्नादेशः यस्मिन् पक्षे न भवति तस्मिन् पक्षे प्रकृते रामशब्दवदेव रूपाणि तत्र भवन्ति इति च अस्माभिः पठितम्। ततः तत्र शसादिषु विभक्तिषु परतः पादादीनां पदादयः ये आदेशाः उक्ताः ताः शसादिभ्यः अन्ये ये प्रत्ययाः वर्तन्ते तेषु परतः अपि क्वचित् तत्र शिष्टप्रयोग परम्परामाश्रित्य एते आदेशाः भवन्ति। अस्य विषयस्य अथवा विशिष्टस्य सिद्धान्तस्य अस्माभिः आरम्भः कृतः आसीत् गते पाठे। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः लक्षिताः। तत्र अथ क्वचित् शसादिभ्यः अन्यत्रापि पदाद्यादेशं साधयितुमाह पद्दन्नो इति सूत्रे इति प्रकारेति प्रकारः सादृश्यम् इति तत्र उक्तं मूले। पद्दन्नो इति सूत्रे प्रभृतिग्रहणं प्रकारार्थम् इति। प्रकारं नाम सादृश्यं, नाम तर्हि सादृश्येन अत्र कः अर्थः लभ्यते? अर्थात् यथा शसादयः प्रत्ययाः वर्तन्ते तत्सदृशं प्रत्ययत्वं येषु वर्तते तादृशाः प्रत्ययाः यदा परतः भवन्ति तदा अपि तत्र पादादीनां पदादयः आदेशाः क्वचित् दृश्यन्ते। समीचीनं। तत्र प्रकारः सादृशम् इत्युक्तमेव तत् अग्रे उक्तं। तच्च प्रत्ययत्वेन बोध्यम् इति। नाम तदेव उक्तं खलु, यथा प्रत्ययत्वं शसादिषु वर्तते
तथैव प्रत्ययत्वं शसादिभ्यः भिन्नेषु प्रत्ययेषु अपि यदि भवति एवं खलु तर्हि तेषाम् अपि तत्र तेषु परतः अपि तत्र पादादीनां पदादयः आदेशाः सम्भवन्ति इत्यर्थः। समीचीनम्। अग्रे कथयति प्रभृतिग्रहणस्य प्रकारार्थत्वे प्रमाणं दर्शयति। तत्र उच्यते भोः भवता नाम पूर्वपक्षिणा उच्यते भोः भवता प्रभृतिग्रहणस्य प्रकारार्थत्वम् अत्र कुतः गृह्यते? आरम्भार्थत्वमेव प्रभृतिशब्दस्य स्वीक्रियताम्। अङ्गीकुर्मः यत् प्रभृतिशब्दस्य प्रकारार्थत्वम् अपि भवति, परन्तु प्रकारार्थत्वं भवता किं प्रामाण्यम् आदाय अत्र प्रकट्यते, किं प्रामाण्यमादाय अत्र उच्यते प्रकारार्थत्वम् एवं खलु तदत्र पृच्छ्यते एवं खलु। अपि च एतेन विचारेण अत्र अजन्तपुल्लिङ्गप्रकरणस्य अस्य पञ्चपञ्चाशस्य अथवा पञ्चपञ्चाशत्तमस्य पाठस्यापि आरम्भः जातः भवति इत्यपि वयं स्मरामः। अस्तु, प्रकृतमनुसरामः। तर्हि नाम प्रकारार्थत्वं नाम सादृश्यं। तर्हि प्रकारार्थत्वे अत्र प्रभृतिशब्दः वर्तते इत्यत्र प्रामाण्यं किम् अस्ति, प्रमाणं किं वर्तते? अतः तत्र प्रमाणं दर्शयति। किम्? अत एवेति। मूले पश्यन्तु, तत्र ततः पूर्वं किम् उक्तवान्? मूले एका पङ्क्तिः वर्तते ततः पूर्वं, तथा च औङः श्यामपि दोषन्नादेशः इति। नाम औङ् कस्य नाम? प्रथमाद्विवचनस्य द्वितीयाद्विवचनस्य च औङ् इति नाम। औङ् इति प्राचां संज्ञा। समीचीनम्। पाणिनिना च औङ् आपः इत्यादिषु एषा संज्ञा विहिता वर्तते। विहिता न, एषा संज्ञा प्रयुक्ता वर्तते। समीचीनं। तर्हि तत्र उच्यते औङः श्यामपि दोषन्नादेशः इति। एवं खलु। नाम तत्र औङि परतः औ इति प्रथमाद्विवचनं यदा परतः भवति अथवा द्वितीयाद्विवचनं यदा परतः भवति तदा तस्य औ इत्यस्य स्थाने श्यामपि नाम शी इति आदेशः यदा भवति तदा तादृश औङः श्याम् अर्थात् शी इति आदेशे कर्तव्ये अपि शी इति सप्तम्यन्तं प्रयुक्तं वर्तते, शी इति ईकारान्तस्य। एवं खलु। दोषन् आदेशः भवति। दोषन् इति आदेशः सम्भवति दोषशब्दस्य स्थाने। पद्दन्नोमास् ऋषसन् यूषन् दोषन् इति। एवं खलु। अयम् आदेशः तत्र सम्भवति इति। सम्यक्। तत्र अत एवेति इति कथयति। अस्तु, व्याख्यात्र यदुक्तं तद् अधुना वर्तते उच्यमानं। ततः पूर्वमेका पङ्क्तिः अस्ति, सा पङ्क्तिः अस्माभिः व्याख्याता। कुतः उच्यते? यतः औङ् यः वर्तते सः शसादिषु नान्तर्भवति खलु। वा न वा? औङ् इति यः वर्तते सः शसादिषु नान्तर्भवति। तर्हि तस्मिन् परतः कथं वा पदादयः आदेशाः स्युः? तत्र एषा युक्तिः आश्रीयमाणा वर्तते यद्भोः शसादयः यथा वर्तन्ते तथैव प्रत्ययत्वं येषां वर्तते औङ् इत्यादीनां वा अथवा सुऔजस् अम् औट् इत्यादीनां वा अथवा अन्येषां वा तेषु परतः अपि क्वचित्, न सर्वत्र, क्वचित्। एवं खलु। एते पदादयः आदेशाः भवन्ति। तेषु एव पदादिषु आदेशेषु औङः स्थाने क्षन्तव्य दोष इत्यस्य स्थाने
दोषन्नादेशः अन्यतमः भवति। समीचीनम्। व्याख्यात्रा उक्तम् आसीत् ग्रहणस्य प्रकारार्थत्वे प्रमाणं दर्शयति अत एवेति। मूले पश्यन्तु। अत एव भाष्ये ककुद्दोषणी इत्युदाहृतः इति। तत्र पश्यन्तु, प्रभृतिग्रहणस्य प्रकारार्थकत्वात् एव इत्यर्थः। अत एव इत्यस्य को अर्थः? प्रभृतिग्रहणस्य प्रकारार्थकत्वमपि स्वीक्रियते, अर्थात् सादृश्यार्थोऽपि स्वीक्रियते। प्रकारार्थकत्वात् एव इत्यर्थः। ततः ककुद्दोषणी याचते महादेवः इत्येवं भाष्ये औङादेशभूतशीभावे परतः, नाम औङादेशस्य स्थाने शीभावः कृतः भवति, तादृशशीभावे परतः उदाहृतः दोषन्नादेशः। एवं खलु? अदेव सङ्गच्छते इत्यन्वयः। अतएव तत्र भाष्यस्य प्रयोगः, भाष्ये प्रयुक्तः अयं प्रयोगः सङ्गच्छते। तत्र ककुद्दोषणी इति प्रयुक्तम्। तत्र दोष इति शब्दस्य स्थाने दोषन् इति आदेशः कृतः। तस्य, तस्मात् परतः औ प्रत्ययः, तस्य स्थाने शी इति आदेशः, औङः श्याम् इति उक्तं खलु। अतः दोषन् ई मेलनेन दोषणी प्रथमाविभक्तेः द्विवचने अथवा द्वितीयाविभक्तेः द्विवचने अयं प्रयोगः भवति। ककुद् शब्देन सह समासः अस्ति दोष इति शब्दस्य, तस्य च स्थाने दोषन् इति आदेशः वर्तते इत्यर्थः। समीचीनम्। अत एव अयम् आदेशः सङ्गच्छते इत्यर्थः। नाम एषः आदेशः सङ्गतः भवति यदि तत्र शसादिषु परतः एव, एवं खलु, पदादयः आदेशाः भवन्ति स्म इत्येव यदि सिद्धान्तः स्यात्, तर्हि तु प्रकृते अत्रापि भाष्यप्रयोगे अपि दोषन्नादेशः न दृश्येत। अयमपि प्रयोगः अनुपपन्नः स्यात्, असङ्गतः स्यात्, एवं खलु। परन्तु अत्र औ इति प्रत्यये परतः यश्च शसादिषु नान्तर्भवति, परन्तु शसादिसदृशः वर्तते। तत्र च सादृश्यार्थम् अस्माभिः प्रतिपादितमेव। शसादिसदृशः वर्तते इति कृत्वा तस्मिन् परतः अपि ककुद् दोष इत्यवस्थायां दोषशब्दस्य स्थाने पद्दन्नो इत्यनेन दोषन् इति आदेशः भवति। ततः द्वितीयाविभक्तेः द्विवचने औ स्थाने शी इति आदेशे सति दोषणी, आदौ दोषणी इति भवति, तदनन्तरम् अणत्वं क्रियते, दोषणी इति रूपं सिद्ध्यति इति भावः। सङ्गच्छते इत्यन्वयः इति। ततः कथयति तेनेति। मूले पश्यामः। तेन पदङ्घ्रिश्चरणो स्त्रियां स्वान्तं हृन्मानसं मनः इत्यादि च सङ्गच्छते इति उच्यते। तेन नाम केन? प्रकारार्थकप्रभृतिग्रहणेन इत्यर्थः। एवं खलु। नाम तत् प्रभृतिग्रहणः, प्रभृति इति शब्दः प्रकारार्थकः गृह्यते। तेन प्रकारञ्च सादृश्यम् इत्युक्तं खलु। सादृश्यञ्च तत्र यद् वर्तते, नाम तदिनञ्च सादृश्यं यथा शसादिषु, नाम यथा शसादिप्रत्ययेषु प्रत्ययत्वं वर्तते, तत्प्रत्ययत्वं पुरस्कृत्य अस्माभिः शसादिभ्यः अन्ये ये प्रत्ययाः वर्तन्ते, एतत् पुनः पुनः अत्र उच्यमानं वर्तते। अतः कुतः? प्रकृते यः सिद्धान्तः चर्च्यमानः वर्तते तस्य अवगमनाय। नाम अस्माभिः पदादयः आदेशाः एते शसादिभ्यः भिन्नाः ये प्रत्ययाः वर्तन्ते तेषु परतः अपि साधनीयाः वर्तन्ते, परन्तु केषाञ्चन शिष्टप्रयोगाणां सिद्ध्यर्थमेव। समीचीनम्। एवं खलु। तदेव तेनेति प्रकारार्थकप्रवृत्तिग्रहणेन इत्यर्थः। अग्रे कथयति पदङ्घ्रीरित्यत्र। पदिति प्रथमा एकवचनं। मूले पश्यन्तु। अमरकोशस्य वाक्यं भवति एतत् समग्रमपि। किं? पदङ्घ्रिश्चरणो स्त्रियां स्वान्तं हृन्मानसं मनः इति। तत्र पदङ्घ्रिः इति यद् वर्तते
तत्र पदम् अङ्घ्रिः एवं छेदः तत्र उच्यते। पद् इति क्षन्तव्यः, पदम् अङ्घ्रिः इति न, पद् अङ्घ्रिः इति। तत्र पद् इति प्रथमा एकवचनं, प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। एवं खलु? तर्हि पश्यन्तु, प्रथमाविभक्तेः एकवचने तु कः प्रत्ययः परतः भवति? पादशब्दात् सुप्रत्ययः। पादशब्दस्य पदादयः आदेशास्तु अस्माभिः शसादिषु परतः खलु पठिताः। शसादिषु विभक्तिषु अयं सुप्रत्ययस्तु शसादिषु नास्ति, शसादिषु नान्तर्भवति। एवं किल अस्य सुप्रत्ययस्य शसादिषु तु अन्तर्भावः नास्ति एव, वा न वा? तथापि अत्र पाद इत्यस्य स्थाने पद् इति आदेशः दृश्यते, कोशे इदं प्रयुक्तं वर्तते। तर्हि तेन ज्ञायते यत् शसादि प्रत्ययसदृशः यः सुप्रत्ययः, तस्मिन् सुप्रत्यये परतः अपि तत्र पाद इत्यस्य पदादेशः भवति इति। अत एव पद् इति रूपं सिद्धं भवति। अग्रे किमुक्तं तत्र? स्वान्तं हृन्मानसं मनः इति कथयति। स्वान्तं हृत् इत्यत्र, हृद् इति, स्वान्तं हृद् इत्यत्र हृद् इति च सङ्गच्छते इत्यर्थः। तत्र पश्यन्तु, स्वान्तम् इत्यस्य पर्यायशब्दः कः? हृद्। एवं खलु? स च हृदय इत्यस्य शब्दस्य स्थाने जातः आदेशः वर्तते, हृद् इति। सम्यक्। अत्रापि प्रथमाविभक्तेः एकवचनं वर्तते, सुप्रत्ययः परतः भवति। अतः यदि तत्र शस् प्रभृतिषु इत्यत्र प्रभृतिशब्दः आरम्भवाचकः एव स्वीक्रियेत, सादृशवाचकः अथवा प्रकारवाचकः न स्वीक्रियेत, तर्हि तु तत्र हृदयशब्दस्य स्थाने हृदादेशः न स्यात्। अतः हृद् इति रूपं तत्र सिद्धं न स्यात्, वा न वा? प्रथमाविभक्तेः एकवचने। अतः सुप्रत्यये परतः अपि अस्य स्थाने हृदय इत्यस्य स्थाने पद्दन्नोमास् इत्यनेन हृदादेशः दृश्यते। अतः प्रभृतिशब्दः सादृश्यार्थकः अर्थात् अथवा प्रकारवाचकः एव अत्र ग्राह्यः। तेन हृदयशब्दस्य सुविभक्तिपरतः अपि तत्र हृदादेशः भवति, अपि च हृदा इत्यादयः प्रयोगाः ये श्रूयन्ते तेपि अन्वाख्याताः भवन्ति इति भावः। एवं खलु? इत्यादि च सङ्गच्छते इत्युक्तं खलु मूले, तत्र कथयति व्याख्याता आदिना निषादिसङ्ग्रहः। निषा शब्दस्य स्थाने निष్ इति आदेशः भवति स्त्रियाम्। अतः तेषामपि सङ्ग्रहः अत्र भवति, नाम तेपि अत्र द्रष्टव्याः, अन्येपि शब्दाः। समीचीनम् इति अस्यां पङ्क्तौ विशेषः भवति। तर्हि एतावता पश्यन्तु, भाष्यस्य ककुद्दोषणी औ प्रत्ययपरतः दोषशब्दस्य दोषन्नादेशस्य उदाहरणं, पदङ्घ्रिचरणौ स्त्रियाम् इत्यत्र पाद इत्यस्य स्थाने पदादेशः सुप्रत्यये परतः, हृन्मानसं मनसः इत्यत्र सुप्रत्यये परतः हृदयशब्दस्य स्थाने हृदादेशः च अस्माभिः दृष्टः। अत्र एते सर्वे प्रत्ययाः तत्र शसादिषु नान्तर्भवन्ति, परन्तु शसादिप्रत्ययैः सह प्रत्ययत्वसादृश्यम् एतेषां वर्तते। अतः एतेषु परतः अपि एते आदेशाः प्रवर्तन्ते इति भावः। समीचीनम्। ततः कथयति आसन्यं प्राणमिति मूले पश्यन्तु। आसन्यं प्राणमूचुः, आसन्यं प्राणम् ऊचुः इति। अग्रे कथयति
आसन्यं प्राणम् ऊचुः इति च अत एव सङ्गच्छते इत्यन्वयः इति। नाम आसन्यम् इति प्रयोगः अपि अतः एव सङ्गच्छते यदा प्रभृतिशब्दः प्रकारवाचकः अस्माभिः स्वीक्रियमाणः वर्तते तदा। समीचीनं। कथयति आसनशब्दस्य आसन्नादेशः इति भ्रमं वारयति। नाम आसन्यः आसन्य इति शब्दः यः वर्तते, आसन्यं प्राणमूचुः इत्यत्र यः श्रूयमाणः वर्तते, तत्र आसनशब्दस्य आसन् इति आदेशः न वर्तते, अपि तु आस्य शब्दस्य स्थाने आसन् इति आदेशः वर्तते इति एतस्य भ्रमस्य निवारणं कुर्वन् अस्ति। अर्थात् भोः काशिकायां यदुक्तम् इति, वृत्तिकारेण यदुक्तम् इति पूर्वम् उक्तं खलु, तत्प्रामादिकम् इति खलु उक्तं तस्य कृते। सः आसन इति अकारान्तस्य शब्दस्य स्थाने आसन् इति नकारान्तादेशं यः कथयति सः तत्तु भाष्यविरुद्धम् अथवा प्रामादिकम् इति, तथा नास्ति। तत्र आस्य शब्दस्य स्थाने आसन् इति आदेशः भवति। अतः यः प्रयोगः श्रूयते आसन्यं प्राणमूचुः इति, अस्मिन् प्रयोगे आसन्यम् इत्यत्र तत्र तस्य रूपसिद्धिं कथयति मूले पश्यन्तु, आस्ये भव आसन्यः, तस्य व्युत्पादनं कथयन् अस्ति। आस्य भवः आसन्यः कथयति प्राणशब्दसमभिव्याहारात् इयमेव व्युत्पत्तिरिति भावः इति। नाम तत्र प्राणशब्दः वर्तते, तत्र आसन्यं प्राणमूचुः द्वितीयान्तं वर्तते, तत्र ऊचुः अर्थात् उक्तवन्तः, आसन्यं प्राणम् अथवा प्राणम् आसन्यम् उक्तवन्तः इति कस्मिंश्चित् प्रसङ्गे प्रयोगः। तर्हि प्राणशब्दसमभिव्याहारात् नाम अस्मिन् वाक्ये प्राणशब्दः प्रयुक्तः वर्तते, तेन अत्र आसन्य इत्यस्य व्युत्पत्तिः आस्ये भवः आसन्यः, आसन्यशब्दस्य व्युत्पत्तिः आस्ये भवः आसन्यः इत्येवमेव वक्तुम् अत्र युज्यते। एवं खलु, यतः यत् आसनं वर्तते यस्य उपरि उपविशामः तस्य कृते कथं वा प्राणं कोऽपि वक्तुं शक्नोति वा न वा? अतः तत्र यदा आसने भवः, आसने प्राणः न भवति, मुखे प्राणः भवितुम् अर्हति, तत्र क्लेशो नास्ति। अपान व्यान उदान समान इत्यादि प्राणैः विभागः खलु क्रियते, मुखे प्राणः भवितुम् अर्हति। अतः प्राणप्रसङ्गः अत्र वर्तते कृत्वा अत्र आसन् इति आदेशः मुखार्थपरकस्य आस्य इति शब्दस्य स्थाने एव जातः वर्तते, न तु आसनम्, आसन इति अकारान्तशब्दः यः वर्तते तस्य स्थाने अयम् आसन्नादेशः न जातः वर्तते इति स्पष्टतां कृतवान् अस्ति ग्रन्थकारः। कथयति शरीरावयवाच्च इति आस्य शब्दात् भवार्थे यत् प्रत्यये आसन्नादेशः, आस्य इत्यस्मात् शब्दात् तत्र भवः इत्यस्मिन् अर्थे शरीरावयवाच्च इत्यनेन सूत्रेण यत् इति प्रत्ययः भवति। एवं खलु, का स्थितिः जायते? आम्, आस्य यत्, आस्य यत् इत्यवस्थायां यत् प्रत्यये परतः, कुतः? तदेव शसादीनां शस्प्रभृतिषु इत्यत्र प्रभृति इत्यस्य प्रकारार्थत्वेन, यतः प्रत्ययत्वं यथा शसादिषु वर्तते तद्वत् अस्मिन् तद्धितप्रत्यये अपि वर्तते। यश्च तद्धितप्रत्ययः यत् इति प्रकृते वर्तते। एवं खलु, अतः तादृशे यत् प्रत्यये परतः अपि क्वचित् एते पदादयः आदेशाः दृश्यन्ते। तेषु च आस्य शब्दस्य स्थाने अयम् आसन् इति आदेशः पद्दन्नोमास इत्यनेन सूत्रेण दृश्यते इत्यर्थः। समीचीनम्। अतः
आसन्य आसन्य सुप्रत्ययः सस्य ऋत्व विसर्गे सति आसन्यः इति सिद्ध्यति। तत्र आसन्य इत्यवस्थायां नस्तद्धिते इत्यनेन सूत्रेण आसन् इत्यत्र यः अन् इति भागः वर्तते तस्य नाम टिभागः सः तस्य लोपः प्राप्तः भवति। परन्तु सः लोपः अत्र नापेक्षितः एवं किल। अत एव तत्र एकं सूत्रम् अग्रे अस्माभिः पठिष्यते। ये चाभावकर्मणोः कथयन्नस्ति। ये चाभावकर्मणोः इति प्रकृतिभावात् तेन प्रकृतिभावः क्रियते। अत्र नस्तद्धिते इत्यस्य प्रवृत्तिः न भवति। तस्य अपवादः अयं प्रकृतिभावः। नाम अयम् अन् टिभागः यः आसन् इति आदेशे वर्तते सः तथैव तिष्ठति इति भावः। समीचीनं। तदेव कथयन्नस्ति प्रकृतिभावात् नस्तद्धिते इति टिलोपो न नाम नस्तद्धिते इत्यनेन टेर्लोपो न भवति इत्यर्थः। समीचीनं। कथयति प्रभृतिग्रहणस्य प्रकारार्थत्वाभावे तु अर्थात् प्रभृतिग्रहणस्य प्रकारार्थत्वं यदि न स्वीकुर्याम तदभावे तु अर्थात् प्रकारार्थत्वाभावे तु इह आसन्नादेशः न स्यात्। नाम आसन्नादेशः एव न स्यात्। कस्य स्थाने? आस्य इत्यस्य शब्दस्य स्थाने। एवं खलु। ततः कथयति नाम कुतः न कथयति यत् प्रत्ययस्य शसादिषु सुप्सु अनन्तरभावात् इति भावः। नाम तद्धितप्रत्ययः यः यत् प्रत्ययः वर्तते सः तु शसादिषु नान्तर्भवति। नाम शसादयः ये वर्तन्ते सुपः तेषु शसादिषु सुप्सु अस्य यत् प्रत्ययस्य अन्तर्भावो न भवति इति कृत्वा सम्यक्। अतः प्रकारार्थत्वस्वीकारे तु क्लेशः एव नास्ति। तत्र तु यथा तत्र प्रत्ययत्वधर्मं पुरस्कृत्य सादृश्यं प्रकट्यते। तदुक्तमेव खलु। तच्च प्रत्ययत्वेन बोध्यं किं सादृश्यम् इति अत्र युक्त्या एते प्रयोगाः साधिताः वर्तन्ते। परन्तु अत्र सूत्रकारस्य इङ्गितम् अस्त्येव इति प्रतिपादयद्भिः एते प्रयोगाः साधिताः वर्तन्ते इति तु अस्ति कश्चन विशेषः। समीचीनम्। अग्रे कथयति पश्यन्तु किं ननु दोषणी इति भाष्ये नपुंसकप्रयोगः अनुपपन्नः। नाम नपुंसकलिङ्गे प्रयोगः कृतः अस्ति भाष्यकारेण किं ककुद्दोषणी भाष्ये यः प्रयोगः कृतः वर्तते सः अनुपपन्नः। नाम सः नोपपद्यते। सः प्रयोगः न युज्यते। कुतः कथयति। नाम पूर्वपक्षस्य आक्षेपः अस्ति एषः। तस्य समाधानं क्रियते। कथयति कुतः दोषं तस्य तथाविधस्य इत्यादौ पुंस्त्वस्यैव प्रयोगदर्शनादित्यत आह। तत्र दोषशब्दस्य द्वितीया विभक्तेः एकवचनम् अस्ति। नाम क्वचित् प्रयोगः अस्ति एषः। तत्र नैषधीयकाव्ये श्रीहर्षेण कृतः प्रयोगः एषः। तस्य वाक्यमिदं दोषं तस्य तथाविधस्य अग्रे व्याख्याता विवक्ष्यति। नाम इत्यादिस्थले तत्र पुंलिङ्गे पुंस्त्वस्य एव प्रयोगदर्शनात् नाम पुल्लिङ्गे एव इत्यादिषु वाक्येषु अयं शब्दः दृश्यमानः वर्तते इत्यत आह। अतः कथयति किं दोषशब्दस्येति मूले पश्यन्तु। दोषशब्दस्य नपुंसकत्वम् अत एव भाष्यात् इति। नाम दोषशब्दः यः वर्तते षकारान्तः तस्य नपुंसकत्वम् अपि भवति। नपुंसकत्वम् अत एव नाम भाष्यप्रयोगसामर्थ्यात्
दोष इति अकारान्तस्य स्थाने दोष इति यः पदन्वमास नैव दोष इत्यस्य स्थाने दोषन् इति यः आदेशः क्रियते सः नपुंसकत्वं कुतः भजते इति चेत् यद्यपि सत्यं पुल्लिङ्गे अपि दोषशब्दः दृश्यमानः वर्तते वा न वा पुल्लिङ्गे अपि दोषशब्दः दृश्यमानः वर्तते परन्तु तस्य अपि च दोष् इति षकारान्तः एकः शब्दः वर्तते तस्य द्वितीयाविभक्तेः एकवचनं प्रयुक्तवान् अस्ति पश्यन्तु दोषं तस्य इति परन्तु तत् पुल्लिङ्गे नपुंसकलिङ्गे तु दोः इत्येव द्वितीयाविभक्तेः एकवचने स्यात् इति अग्रे वक्ष्यते समीचीनं तर्हि वस्तुतः दोष इति शब्दस्य स्थाने अयं दोषन् इति आदेशः समीचीनं षकारान्तः यः आदेशः यद्यपि पूर्वं सूत्रार्थे तु तत्र अकारान्तत्वेन अस्य दर्शनं जायते अकारान्तत्वेन विद्यमानस्य दोष इत्यस्य स्थाने अयं दोषन् इति आदेशः प्रायः न दोष् इति यः वर्तते षकारान्तः तस्य स्थाने अयं दोषन् इति आदेशः इति अत्र स्मर्तव्यम् सम्यक् सद्यः एतावता विवरणेन तु तथैव अस्ति ज्ञायमानम् सम्यक् दोषशब्दस्य इति मूले उक्तं दोषशब्दस्य नपुंसकत्वम् अतएव भाष्यात् अत एव इति तत्र व्याख्याता कथयति ककुद्दोषणी इति भाष्यादेव ज्ञेयम् इत्यर्थः एवं खलु नाम भाष्ये तथा नपुंसकलिङ्गे अपि दोषशब्दस्य प्रयोगः कृतः भवति अतः भाष्यमत्र प्रमाणं भवति यत् अयं शब्दः नपुंसकलिङ्गे अपि वर्तते इति भावः सम्यक् अग्रे कथयति तेन दक्षिणमिति मूलं प्रति गच्छन्तु किं कथयति तेन दक्षिणं दोर्निशाचरः इति संगच्छते इति एवं खलु तत्र प्रयोगः वर्तते पश्यन्तु तम् उपाद्रवत् उद्यम्य दक्षिणं दोर्निशाचरः इति रघुवंशे इति रघुवंशे एवं प्रयोगः कृतः वर्तते दक्षिणं दोः तं दक्षिणं दोः उपाद्रवत् उद्यम्य निशाचरः एवं रीत्या तत्र अन्वयः कथयति दक्षिणं तस्य अन्वयं कथयति दक्षिणं दोः उद्यम्य तम् उपाद्रवत् इत्यन्वयः तम् इत्यस्य तम् इति दोः इत्यस्य विशेषणं नास्ति तम् इति तु कस्यचित् अन्यस्य कृते विशेषणं प्रयुक्तं वर्तते दोः विशेषणं वर्तते दोः इत्यस्य विशेषणं वर्तते दक्षिणं नपुंसकलिङ्गे तद् वर्तते दक्षिणं दोः उद्यम्य तम् उपाद्रवत् इत्यन्वयः इति तत्र सम्बन्धः अस्याः पङ्क्तेः ज्ञातव्यः कथयति दोषशब्दस्य द्वितीयैकवचनं दोः इति द्वितीयाविभक्तेः एकवचने दोः इति भवति पुंस्त्वे दोषमिति स्यादिति भावः पुंस्त्वे सति तु दोषम् इति भवति परन्तु तथा न प्रयुक्तं तत्र दोर्निशाचर इति प्रयुक्तं दोर्निशाचरः इति प्रयुक्तं दक्षिणं दोः इति प्रयुक्तं दक्षिणं दोः उद्यम्य इति प्रयुक्तं तर्हि नपुंसकलिङ्गे द्वितीयाविभक्तेः एकवचनं दोः भवति पुंलिङ्गे तु दोषम् इति भवति सम्यक् तदेव कथयति पुंस्त्वे दोषम् इति स्यादिति भावः इति तर्हि पश्यन्तु नाम अयं यः प्रयोगः वर्तते रघुवंशे यत्र नपुंसकलिङ्गे अयं प्रयोगः प्रयुक्तः वर्तते नपुंसकलिङ्गे अयं शब्दः व्यवहृतः वर्तते सोऽपि सङ्गच्छते इत्यर्थः सम्यक् अग्रे कथयति ननु भाष्यानुसारात् दोषशब्दस्य नपुंसकत्वम् एव स्यादित्यत आह नाम भाष्यप्रामाण्यं यदि स्वीकुर्यामः तर्हि भाष्यप्रामाण्यं पुरस्कृत्य तु तत्र
दोष इति यः शब्दः तस्य नपुंसकत्वमेव स्यात्, परन्तु पुल्लिङ्गे अपि प्रयोगाः श्रूयन्ते खलु, वा न वा? दोषं तस्य तथाविधस्य इत्यादौ, नाम तदेव नैषधीये काव्ये तत्र पुल्लिङ्गे श्रूयमाणः वर्तते अयं प्रयोगः। तर्हि कथम् अङ्गीकृतं? वैयाकरणेभ्यः तु भाष्यकारः ऋषिः परमप्रमाणभूतः। तत्र च नपुंसकलिङ्गे वर्तते, पुनः रघुवंशमहाकाव्ये अपि नपुंसकलिङ्गे तत्र व्यवहारः श्रूयमाणः वर्तते। एवं किल? तर्हि तत्र कथं वा अस्माभिः सङ्गतिः कर्तुं शक्यते? नाम नपुंसकत्वम् अङ्गीकर्तव्यं वा पुल्लिङ्गत्वम् अङ्गीकर्तव्यं वा? कस्य? दोष इति शब्दस्य। इत्यत आह इति आह, किम् आह? भुजेति। मूले पश्यन्तु किं कथयति। भुजबाहु प्रवेष्टोदोः इति। तत्र कथयति व्याख्याता, भुजबाहु प्रवेष्टोदोः इति कोशात् पुंस्त्वमपि इत्यर्थः। नाम कोशे पुंस्त्वं नाम पुल्लिङ्गे अपि श्रूयते, एवं खलु? कोशस्य पङ्क्तिः भवति, भुजबाहु प्रवेष्टोदोः। तर्हि कथमुच्यते यत् अत्र पुल्लिङ्गे एव वर्तते? कथयति अग्रे तदेव, नन्वयं कोशः दोषशब्दस्य नपुंसकत्वे अपि उपपन्नः। नाम नपुंसकलिङ्गे अपि दोः इत्येव रूपं भवति खलु। पुल्लिङ्गे यदि दोः प्रथमाविभक्तेः एकवचने तु उभयत्र समानमेव रूपं। पुल्लिङ्गे अपि नपुंसकलिङ्गे अपि दोः इत्येव, तदेव कथयति। नाम नन्वयं कोशः, नाम अयं कोशः यः उदाहृतः, यः उदाह्रियमाणः वर्तते, सः नपुंसकलिङ्गे अपि उपपन्नः, नाम नपुंसकलिङ्गत्वमपि उपपादयति अस्य शब्दस्य इत्यत आह। अतः कथयति साहचर्यादिति। तत्र पश्यन्तु, भुजबाहु प्रवेष्टोदोः इति साहचर्यात् पुंस्त्वमपि इत्युच्यते। अर्थात् साहचर्यवशात् अस्य दोष इति शब्दस्य पुल्लिङ्गत्वमपि वर्तते इति। समीचीनम्। अपि च अकारान्तदोषशब्दः नास्ति अत्र स्थाने, अतः तत्र सूत्रार्थकरणसमये तत्र प्रायः लेखने दोषः अस्ति। तत्र दोष इति षकारान्तः एव अस्ति इत्येव तत्र प्रतिपादनीयम्, इत्येव तत्र कर्तव्यम्। अकारान्तस्तत्र दोषयुक्तः इत्येव कथयामि। अकारान्तः दोषशब्दः नास्ति, तत्र दोष इति षकारान्तः वर्तते। समीचीनम्, अस्तु। आं, तर्हि कोशं दृष्ट्वापि कथं वक्तुं शक्नुमः पुल्लिङ्गे एव एषः शब्दः, वा न वा? न खलु तथा वक्तुं शक्नुमः। यथा नपुंसकलिङ्गे प्रथमाविभक्तेः एकवचने, पुल्लिङ्गे प्रथमाविभक्तेः एकवचने दोः इति समानं भवति, एवं किल? तत्र उक्तं साहचर्यादिति भावः। नाम साहचर्यात् पुंस्त्वमपि। तत्र पुल्लिङ्गभुजादिशब्दसाहचर्यादित्यर्थः इति कथयति। नाम तत्र भुजबाहु नाम भुजशब्दः पुल्लिङ्गे, बाहुशब्दः पुल्लिङ्गे, एवं खलु? तत्र प्रवेष्टः इति पुल्लिङ्गे वर्तते। नाम एते शब्दाः तत्र पुल्लिङ्गे पठिताः वर्तन्ते सर्वेपि। तेषां शब्दानां साहचर्येण, नाम तेषां शब्दानां साहचर्यं भजते अयं दोष इति शब्दः, दोः इति यः प्रयुक्तः वर्तते, साहचर्यवशात् तेऽपि पुल्लिङ्गे वर्तन्ते इति कृत्वा अयमपि शब्दः अत्र पुल्लिङ्गे एव इति। कुतः इदमुच्यते तद् कथयति। साहचर्याच्च कुत्रचित् इति कोशे परिभाषितत्वादिति भावः। नाम कोशे यदि अमरकोशे वयम् आरम्भे पश्यामः तर्हि तत्र उच्यते साहचर्याच्च क्वचित्। नाम मम अस्मिन् कोशग्रन्थे भवद्भिः शब्दानां लिङ्गज्ञानं कथं कर्तव्यं, कः शब्दः कस्मिन् लिङ्गे वर्तते इति तत्र उच्यते। यदि भवन्तः आरम्भे एव पश्यन्ति अमरकोशम् उद्घाट्य, तर्हि तत्र एकः श्लोकः एव वर्तते। तस्य श्लोकस्य अयम् अंशः भवति, साहचर्याच्च क्वचित् इति। कुत्रचित् नाम कुत्रचित् लिङ्गानां ज्ञानं साहचर्यवशात् ज्ञातव्यं। यथा दोः इत्यस्य किं लिङ्गम् इति ज्ञानं यदि कर्तव्यं, तर्हि सः येषां शब्दानां साहचर्ये वर्तते,
ते यस्मिन् लिङ्गे वर्तन्ते तदेव लिङ्गं तस्य अन्यस्यापि शब्दस्य ज्ञातव्यं यदि सः शब्दः उभयलिङ्गी अथवा त्रिलिङ्गी वर्तते। तर्हि वयमत्र पश्यन्तः स्मः, भुजशब्दः, बाहुशब्दः एते सर्वे पुल्लिङ्गे पठिताः अस्मिन् शब्दे इति कृत्वा एतेषां साहचर्ये अयं दोष् इति शब्दः पठितः दोः इति रूपेण अयमपि पुल्लिङ्गः वर्तते इति अर्थः। अतः कोशे पुल्लिङ्गे अपि दृश्यते अयं शब्दः इति भावः। तर्हि भाष्ये तु नपुंसकलिङ्गे वर्तते। तर्हि अग्रे अग्रे अत्र प्रतिपादयिष्यते यत् अयं शब्दः पुल्लिङ्गे अपि वर्तते नपुंसकलिङ्गे अपि वर्तते इत्यर्थः। समीचीनम्। अग्रे कथयति व्याख्याता दोषशब्दस्य पुंस्त्वसाधने फलं दर्शयति इति। नाम दोषशब्दः यः वर्तते तस्य पुंस्त्वं कुतः साध्यमानं वर्तते कोशादिप्रामाण्यं दर्शयित्वा, एवं खलु। भाष्ये नपुंसकत्वेन व्यवहारः कृतः खलु। कथयति दोषन्तस्येति मूले पश्यन्तु, दोषन्तस्य तथाविधस्य भजतः इति। एवं किल। कथयति दोषन्तस्य तथाविधस्य भजतश्चापस्य गृह्णन् गुणम् इति श्रीहर्षः। तदेव पूर्वमपि एतेन वाक्येपि चर्चितम् ईषत्, नाम व्याख्यात्रा एव चर्चितम्। अधुना समग्रां पङ्क्तिम् अत्र ददाति। मूले अपि चर्चितः वर्तते अयं श्रीहर्षप्रयोगः। समीचीनं। कथयति तस्य नाम अन्वयं कथयति अस्य श्लोकांशस्य। दोषम् अर्थात् हस्तं दूषणञ्च भजतः चापस्य गुणं मौर्वीम् अतिशयञ्च गृह्णन् इति अन्वयः। एवं रीत्या अन्वयः वर्तते। विशिष्य तत्र कः प्रसङ्गः वर्तते इति हर्षकाव्ये द्रष्टव्यं। कथयति अत्र दोषम् इति दोषशब्दस्य पुल्लिङ्गद्वितीयैकवचनम् इति। दोषमिति यद् वर्तते दोषशब्दस्य पुल्लिङ्गस्य द्वितीयाविभक्तेः एकवचनं वर्तते, एवं खलु। कथयति अत्र सुप्रभृतिषु इति वाच्ये षष्प्रभृतिषु इति वचनात् नैव अग्रे अन्यः विचारः। नाम पुल्लिङ्गत्वं कुतः उक्तम् इति चेत् पुल्लिङ्गे अपि रूपाणि दृश्यन्ते। पुल्लिङ्गे अपि दोष इति शब्दस्य षकारान्तस्य मूर्धन्यान्तस्य तत्र प्रयोगः दृश्यते। नपुंसकलिङ्गे अपि दृश्यते। तर्हि तेन किं ज्ञायते, अयं शब्दः उभयलिङ्गी, तावदेव। उभयलिङ्गे अपि प्रयुज्यते इति भावः। सम्यक्। भाष्यादिप्रामाण्येन नपुंसकलिङ्गे अपि अस्य प्रयोगः वर्तते, कोशप्रामाण्येन कविप्रामाण्येन च पुल्लिङ्गे अपि अस्य प्रयोगः दृश्यते इति भावः। समीचीनम्। इति एकः विषयः। अग्रे कश्चन विशेषः इदानीं पद्दन्नो मास् इति सूत्रविषये उच्यमानः वर्तते। कः कथयति अत्र सुप्रभृतिषु इति वाच्ये, एवं खलु। नाम षष्प्रभृतिषु इति अपेक्षया सुप्रभृतिषु इति खलु कथयितुं शक्नोति स्म। किमर्थं षष्प्रभृतिषु इत्युक्तवान्। कथयति सुप्रभृतिषु वाच्ये षष्प्रभृतिषु इति वचनात्, एवं खलु। सुपि क्वचिदेव पदाद्यादेशाः इति गम्यन्ते। नाम सुपि सति अर्थात् सुवौजस अमौट् इति पञ्चसु प्रत्ययेषु परतः क्वचिदेव पदाद्याः आदेशाः भवन्ति, न तु सर्वत्र। तत्रापि केचन चिताः एव शिष्टाः प्रयोगाः तादृशाः वर्तन्ते, यथा हृद्, ककुद्दोषणी, एतादृशाः केचन एव आदेशाः वर्तन्ते। यत्र तत्र सुटिपरतः अपि, यद्यपि सुपिपरतः इति उक्तवान्, सुपि क्वचिदेव, वस्तुतः सुटि इति वक्तव्यं। यतः सुवौजस् अम् औट् एतेषां सुट् इति वर्तते। सम्यक् सम्यक्। क्वचिदेव पदाद्याः, नाम पद्दन्नो मास् इत्यनेन पदादयः ये आदेशाः वर्तन्ते ते पदाद्यादेशाः भवन्ति इति गम्यते। नाम इति एषः सिद्धान्तः अत्र आविष्कृतः भवति। अन्यथा सर्वेषामपि दन्तादीनां सुवौजस् अम् औट् इति प्रत्यये पञ्चके परतः अपि
तत्र नाम दन्तादीनाम् इति न, पादादीनां पदादयः आदेशः स्युः तत्तु नेष्टं, परन्तु केचनैव क्वचिदेव केचन प्रयोगाः तत्रैव एषा व्यवस्था इति भावः। सम्यक्। एवं खलु। एवञ्च एतावता पद्दन्नुमास इत्यादि सूत्रगतः विशेषः अपि अत्र चर्चितः भवति। सम्यक्। दोषशब्दस्तु नपुंसकलिङ्गे अपि अस्ति, पुल्लिङ्गे अपि अस्ति इति कृत्वा तस्य अत्र चर्चा कृता, तावदेव। समीचीनम्। अन्यत्र इतरासु विभक्तिषु च परतः तस्य दोषनादेशपक्षे अन्यानि रूपाणि अपि द्रष्टव्यानि। अन्यथा तत्र दोष इति पुल्लिङ्गे यथा रूपाणि भवन्ति तस्य, अथवा नपुंसकलिङ्गे च यथा रूपाणि भवन्ति तथैव भविष्यन्ति। दोषन् पक्षे तु तत्र दोषणी इत्यादीनि रूपाणि अपि ज्ञेयानि इति भावः। समीचीनम्। ततः अग्रे कथयति, द्वयोः अह्नोः इति। मूले पश्यन्तु किमुक्तवान्। नाम द्वयह्न इति शब्दविषये इदानीं विशेषः कश्चन वक्तुम् आरब्धः वर्तते। पद्दन्नुमास इति सूत्रगतः विशेषः सम्पन्नः। आम्, विभाषाङीष्योः इति यत् सूत्रं पठितं तस्य सूत्रस्य सम्बन्धः इतोपि अग्रे वर्तते अत्र। समीचीनम्। तर्हि तत्र द्वयोः अह्नोः भवः द्व्यह्नः इति खलु रूपं साधितं मूले। तत् कथं सिद्ध्यति तत् पश्यन्तु। द्वयोः अह्नोः भवः कथयति, तद्धितार्थ इति समासः। द्वयोः अह्नोः भवः इति लौकिकविग्रहः भवति। अलौकिकविग्रहः द्वि ओस् अहन् ओस् इत्येवं रीत्या भवति। समीचीनं। द्वयोः अह्नोः भवः इत्यस्मिन् अर्थे तदेव द्वि अहन् यण् भवति। द्व्यहन् अथवा द्वि अहन् इत्यवस्थायां तदेव भवार्थकः प्रत्ययः अत्र कालाठञ् इत्यनेन ठञ् प्रत्ययः वक्ष्यते। तदेव आदौ अत्र तद्धितार्थोत्तरपदसमाहारे च इत्यनेन समासः उच्यते। तच्च सूत्रं समासप्रकरणे विस्तरेण पठिष्यते। समीचीनं। ततः कालाठञ् इति ठञ्, तेन सूत्रेण ठञ् इति प्रत्ययो भवति। तत्र भवः इत्यस्मिन् अर्थे, अर्थात् द्वयोः अह्नोः भवः इत्यस्मिन् अर्थे। तत्र उच्यते द्विगोर्लुग्नपत्ये इति लुक्। नाम कालाठञ् इत्यनेन तत्र भव इत्यस्मिन् अर्थे यः ठञ् प्रत्ययः कृतः तस्य लुक् भवति। किम् अवशिष्यते? द्वि अहन् इत्येव अवशिष्यते। समीचीनं। ततः अग्रे कथयति, राजाः सखिभ्यश्टच इति टच् द्वि अहन् अ। सम्यक्। ततः एकं सूत्रम् अह्नोह्न एतेभ्यः इति अह्नादेशः इति। एवं खलु। द्वि अहन् अ इत्यवस्थायां तत्र अहन् इत्यस्य शब्दस्य स्थाने अह्नः अह्न इति अकारान्तादेशः भवति। अहन् इति शब्दः वर्तते खलु, तस्य स्थाने अह्न इति आदेशः भवति। का स्थितिः जायते? द्वि अह्न अकारलोपः, द्वि अह्न द्वि अह्न यण भवति। द्व्यह्न इति अकारान्तः आदेशः सिद्धः भवति। तत्र रामशब्दवत् रूपाणि। एषा सर्वापि प्रक्रिया अस्माभिः समासप्रकरणे काचित् तद्धितप्रकरणे च पठिष्यते। यतः अत्र समाससम्बन्धीनि सूत्राणि वर्तन्ते, सूत्रं वर्तते तद्धे तद्धितार्थोत्तरपदसमाहारे च इति तद्धितसम्बद्धसूत्रद्वयं वर्तते। कालाठञ् द्विगोर्लुग्नपत्ये राजाः सखिभ्यश्च इत्यपि तद्धितसम्बद्धः एव तद्धितसम्बद्धमेव सूत्रं वर्तते। तद्धिताधिकारे वर्तते, समासान्तेषु पठ्यते। एतत्सर्वमपि अग्रे पठिष्यते। तर्हि द्वि अह्न यणि सति द्व्यह्न अकारान्तशब्दः सिद्ध्यति। रामशब्दवत् रूपाणि भवन्ति। द्व्यह्नः द्व्यह्नौ द्व्यह्नाः द्व्यह्नं द्व्यह्नौ द्व्यह्नान् इति
इमानि यथा भवन्ति तद्वत्। सम्यक्। रामशब्दरूपाणि चेत् क्लेशः एव नास्ति। द्वितीया तृतीया चतुर्थी पञ्चमी षष्ठी। सप्तम्यां तत्र विशेषः अस्ति, तत्रापि एकवचने। तत् कथयन्नस्ति व्याख्याता। पश्यन्तु, ङौ विशेषमाह इति। नाम तत्र ङि परतः द्व्यह्न ङि द्व्यह्न इ इत्यवस्थायां विशेषं कथयति। किं सूत्रं तत्र उपादीयते, नाम सूत्रं तत्र उपस्थाप्यते। तच्च सूत्रं वर्तते एवं। किं कथं पठामि। संख्याविसाय पूर्वस्याह्नस्याः नन्यतरस्यां ङौ एवं। सम्यक्। सूत्रे तत्र संख्याविसाय पूर्वस्य इति एकं पदं भवति, षष्ठीविभक्तेः एकवचनान्तम्। अह्नस्य इति अह्न इति शब्दस्य षष्ठीविभक्तेः एकवचनान्तं भवति द्वितीयं पदं। तृतीयं पदं भवति अहन्, प्रथमाविभक्तेः एकवचनान्तं तत्पदं भवति। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं भवति। ङौ ङौ इति ङि इत्यस्य सप्तमीविभक्तेः एकवचने भवति ङौ। ङि इति प्रत्ययः सप्तमीविभक्तेः एकवचनसंज्ञकः। समीचीनम्। तदेव व्याख्याता कथयति। संख्या च विश्च अत्र संख्याविसाय पूर्वस्य इत्यस्य विग्रहं कथयन्नस्ति व्याख्यातारं पश्यन्तु। संख्या च विश्च सायश्च संख्याविसायाः इति। एवं खलु। ते पूर्वे यस्मात् इति विग्रहः। ते पूर्वे यस्मात् सः संख्याविसाय पूर्वः अथवा तत् संख्याविसाय पूर्वं शब्दरूपं वा अथवा शब्दः वा कश्चन। एवं खलु। तस्य संख्याविसाय पूर्वस्य एवं खलु इति विग्रहः उच्यते अत्र। सूत्रार्थः इति अभिप्रेत्य आह संख्येत्यादिना मूले पश्यन्तु। संख्यादिपूर्वस्य नाम संख्यापूर्वस्य विपूर्वस्य, वि इति उपसर्गः वा अथवा प्रादिः वा, विपूर्वस्य सायपूर्वस्य च संख्यादिपूर्वस्य अह्नस्य नाम अह्न इति शब्दः यः वर्तते तस्य अहन् इति आदेशः भवति। अह्न इति अकारान्तः शब्दः, अहन् इति नकारान्तः शब्दः इति आदेशः वा अर्थात् विकल्पेन भवति। स्यान् ङौ अर्थात् स्यात् ङौ, यरो नासिको नासिको वा इत्यनेन स्यात् इत्यस्य तकारस्य नकारः जातः वर्तते। स्यात् ङौ नाम ङि इति प्रत्ययः यदा परतः भवति तदा इत्यर्थः। समीचीनम्। कथयति संख्यापूर्वमुदाहरति। इदानीं संख्यापूर्वस्य अह्न इत्यस्य अकारान्तस्य अह्नादेशस्य उदाहरणानि द्रक्ष्यन्ते, तदा विपूर्वकस्य द्रक्ष्यन्ते, तदा सायपूर्वकस्य च उदाहरणानि द्रक्ष्यन्ते अथवा उदाहरणं द्रक्ष्यते। समीचीनम्। तत्र उदाहरणत्रयम् अस्माभिः साधनीयं वर्तते। सप्तमीविभक्तेः एकवचने मूले पश्यन्तु। द्व्यह्नि द्व्यहनि द्व्यह्ने इति। समीचीनं। कथयति संख्यापूर्वम् उदाहरति। द्व्यह्नि द्व्यहनीति कथयति अल्लोपे तदभावे च रूपम् इति। नाम तत्र विभाषाज्ञस्योः एवं खलु। नाम तत्र संख्यापूर्वं नाम संख्यापूर्वं वर्तते खलु, द्वि इति शब्दः वर्तते खलु, यः एकवचने यः शब्दः अस्माभिः साधितः द्व्यह्न इति। तत्र अह्न इति शब्दः यः वर्तते तस्य अहन् आदेशः केन? संख्याविसायपूर्वस्याह्नस्याह्नन्यतरस्यां इत्यनेन अहन् इति आदेशः क्रियते। तर्हि का द्व्यहन् ङि इति खलु स्थितिः। तत्र विभाषाज्ञस्योः इति सूत्रं पूर्वं पठितं। तेन अल्लोपः यस्मिन् पक्षे क्रियते, अन् इत्यस्य यः अकारः तस्य लोपः यस्मिन् पक्षे भवति तदा द्वि अह् न इ द्व्यह्नि इति रूपं भवति। इ अर्थात् ङि प्रत्ययस्य इकारः अवशिष्टः भवति। तत् तावदेव। सम्यक्। यस्मिन् पक्षे तेन रूपं न भवति, यथा यूष्णि यूषणि इति रूपद्वयं साधितं खलु, यस्मिन् पक्षे अहन् इत्यस्य अकारस्य लोपः न भवति तत्र द्व्यहनि इति रूपं भवति।
द्वितीयं रूपं सम्यक्। तृतीयम् अस्ति पश्यन्तु, द्व्यह्ने। तत्र कथयति अह्नादेशाभावे रूपं नाम संख्याविसाय इत्यादिना सूत्रेण यस्मिन् पक्षे अह्न इति अकारान्तस्य अहन् इति नकारान्तादेशः न भवति तस्मिन् पक्षे रामशब्दवत् रूपम् एव अत्र भवति। अह्ने रामे इतिवत् अह्ने इति भवति। सम्यक् सम्यक्। इति तु संख्यापूर्वकस्य उदाहरणं दत्तम्। इदानीं तत्र विपूर्वकस्य उदाहरणं ददाति। विपूर्वम् उदाहरति, मम पुस्तके उदहरति इति जातमस्ति, तत्र आकारः योजनीयः। विपूर्वकम् उदाहरति। विगतमिति पश्यन्तु मूले विगतम् अहः, व्यह्नः, व्यह्नि, विगतम् अहः व्यह्नः इति प्रथमाविभक्तेः एकवचनस्य रूपं भवति। सम्यक् सम्यक्। तत्र कथयति प्रादयो गताद्यर्थे प्रथमया इति समासः इति वार्तिकम् अग्रे पठिष्यते। तेन वार्तिकेन वि अपि च अहन् इत्यनयोः समासः क्रियते। अपि च कथयति पूर्ववदह्नादेशः नाम द्व्यह्न इत्यत्र यथा अह्नादेशः अस्माभिः यैः सूत्रैः कृतः तद्वद् अत्रापि सः अह्नादेशः भवति इत्यर्थः। अतः वि अह्न व्यह्न इति रूपं सिद्धं भवति। सम्यक्। तदा प्रथमाविभक्तेः एकवचने तु व्यह्नः इति रूपं भवति। सर्वाणि रूपाणि रामशब्दवत्, परन्तु सप्तमीविभक्तेः एकवचने संख्याविसाय इति सूत्रेण विपूर्वकत्वमस्य वर्तते इति कृत्वा अहन् इत्यस्य अकारान्तस्य स्थाने अहन् इति आदेशः वि अहन् व्यहन् इति सिद्ध्यति। तस्य विभाषाङीष्योः इत्यनेन सूत्रेण ङि प्रत्यये परतः हकारोत्तरवर्तिनः अकारस्य विकल्पेन लोपः, यथा पूर्वस्मिन् उदाहरणे कृतम्। अतः यत्र अलोपः भवति तत्र व्यह्नि, यत्र न भवति तत्र व्यहनि, यत्र अह्नादेशः न भवति तत्र रामे इतिवत् व्यह्ने अथवा अह्ने इतिवत् व्यह्ने इति रूपं भवति इति भावः। समीचीनम्। अग्रे कथयति सायपूर्वम् उदाहरति। अह्नः सायः इत्यादिना मूले पश्यन्तु अह्नः सायः सायाह्नः इति विग्रहः उच्यते। कथयति अतएव ज्ञापकात् एकदेशी समासः। अह्नः सायः नाम दिनम् अस्ति, इदम् एकं दिनं वर्तते, तस्य दिनस्य एकदेशः सायः भवति। अत्र ज्ञापकबलादेव एकदेशी समासः उच्यते। पूर्वपरावरधरोत्तरमेकदेशिनैकाधिकरणे एतेन सूत्रेण अत्र एकदेशीसमासः न प्राप्यमाणः भवति। एषः समासस्थः विषयः वर्तते। यदा भवन्तः एकदेशीसमासं समासप्रकरणे तत्पुरुषस्य भेदः भवति। एकदेशीसमासः समासप्रकरणे यदा एकदेशीसमासं पठिष्यन्ति तदा ज्ञास्यते। तेन अत्र समासस्य प्राप्तिः न भवति, परन्तु प्रकृते तत्र सायपूर्वकस्य अहन् इत्यस्य अह्नादेशः अह्न इत्यस्य अहन् इति नकारान्तादेशः उच्यमानः वर्तते। एतेनैव ज्ञायते यद् अत्रापि एकदेशीसमासः कर्तुं शक्यः। नाम प्रकृते सायपूर्वकस्य अह्न इति अकारान्तस्य अह्नादेशः एव ज्ञापकः भवति, परन्तु एतदवगन्तुं भवद्भिः एकदेशीसमासप्रकरणं तत्पुरुषस्य अवान्तरप्रकरणं यद्भवति तत् श्रोतव्यं भविष्यति। ततः परमत्र पूर्णतया स्पष्टता भविष्यति। सम्यक्। आम्, तर्हि अह्नः सायः एवं खलु। यथा कायस्य पूर्वं पूर्वकायः इति उच्यते खलु, तद्वद् अत्रापि अह्नः सायः, अह्नः इति षष्ठीविभक्तिः वर्तते, सायः सायाह्नः भवति इति। सम्यक्। तर्हि अत्र साय अहन् इत्यवस्थायाम् अहन् शब्दस्य स्थाने तद् अह्नादेशः भवति। अह्नोऽह्न एतेभ्यः एवं खलु। तर्हि सायाह्नः रामवत् रूपाणि भवन्ति षष्ठीं यावत्, सप्तमी एकवचनं षष्ठी बहुवचनं यावत्। सप्तमी विभक्तेः एकवचने विशेषः अस्ति, द्विवचने बहुवचने तु सर्वाणि रूपाणि तत्र रामशब्दवदेव भविष्यन्ति, तत्र नास्ति क्लेशः। तर्हि तदेव सायपूर्वकस्य अह्न इत्यस्य स्थाने अहन् इति आदेशः एवं खलु। सायाहन् ङि
विभाषाङीष्योः इत्यनेन विकल्पेन अलोपः। सायाह् न इ सायाह्नि इति सप्तमीविभक्तेः एकवचने एकं रूपं भवति। यत्र विभाषाङीष्योः इत्यनेन यस्मिन् पक्षे अलोपः न भवति तत्र सायाह्नि इति रूपम्। यत्र अह्न इत्यस्य अकारान्तस्य अहन् इति नकारान्तादेश एव न भवति तत्र रामे अथवा अह्ने अथवा व्यह्ने इतिवत् सायाह्ने इति रूपं भवति। समीचीनं। किं कथयति अग्रे व्याख्याता पश्यन्तु। इत्यदन्तप्रकरणं नाम अयम् अकारान्तप्रकरणं नाम एतावता अकारान्तपुल्लिङ्गशब्दानां व्याख्यानम् अथवा व्यवस्था अथवा प्रपञ्चनं परिसम्पन्नं समाप्तं। मया उक्तमासीत् यत् वयं प्रत्याहारवर्णक्रमानुसारम् अत्र शब्दान् पठिष्यामः। एतावता अकारान्तपुल्लिङ्गशब्दानां विषये पठितम्। इतः अग्रे वयम् आकारान्तपुल्लिङ्गशब्दानां व्यवस्थां पठिष्यामः। मूलेपि उक्तम् इत्यदन्ताः अकारान्तशब्दाः एते सम्पन्नाः। एतावान् विशेषः एतत् सूत्रगतः भवति। अग्रे वयम् अग्रिमं विचारम् आदाय उपस्थिताः भविष्यामः। तावता अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र अजन्तपुल्लिङ्गप्रकरणस्यास्य पञ्चपञ्चाशः पाठः एषः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।